श्रीगणेशाय नमः ॐ अस्य श्रीरामरक्षा सूद्रमन्त्रस्य बुधौविषुदर्षिः श्रीगीता रामचन्द्रोदेवता अनुष्ठन्दः सीताशक्तिः श्रीमद्वमालगीरभं श्रीरामचन्द्रप्रीत्यर्धे रामरक्षासूद्रमन्त्रयवे विनियोगः परध्यानं ध्याये धृतशरधनुषं बद्धपदमासनस्थम् पीतं वासो वसानन्नवकमलजलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारोदसीता मुखकमलमिलल्लोजनन्यीरलाभन् नानालङ्कारदीप्तं दधतमुजटा मण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुणाथस्याशतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसा महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेदं जटामुकुटवण्डितं सासितो न धनुरपाणापाणिन्नप्तञ्चरान्तकम् स्वलीलया जगत्रातु माविरभूतमजं विभुम् रामरक्षां पठेत् प्राज्ञः पापघनीयं सर्वकामनां शिरो मे राघवः पातो सो तो सल्ले यो द्रष्टव्य पातो विश्वाविद्रह प्रियशुद्धि ग्राहणं बाध्मखत्राता मुखं सो मित्रवत्सरा जुम्हा मिद्यान दिह्पातो पंधम भरदावं दिरा स्कंधो ऋब्यायुधापातो भुजो भग्नेश कार्मका करोसीता पतिह्पातो रधियंजामद अग्निदित बध्यं बाध्मखर्द्वंसि न सुग्रीवेशः कटिपातो सप्तिनी हनुमतृभू उरूर्भोत्तमः पातो, उरूर पातो रक्षः कुदविनाशकृलने सेतुकृत्पातो जङ्घे दशमुखान्तकः पादौ विभीषणश्रेदः पातु रामोऽखिलम्बू एतां रामो लोपेतां रक्षायः सुकृते पुठेत् सचिरायुःसुखी पुत्री विजयी विनयी भवेत् पाताल भूतल व्योम चारिण छद्मचारिण न राम रामेति रामभद्रेति भद्रेति रामचंद्रेति वा स्मरन मुक्तिं निलिप्यते पापैर्भुक्ति मुक्ति च विंदति जगज्जयेत्रैक मंत्रेण राम ना यः कंठे धारयेत् तस्य परस्थाः सर्वसिद्धयः वज्र पञ्जरनामेयो रामकवचो स्मरेत अव्याहतात्य सर्वत्र नवदे जयमंगम वरम आदिष्टवान यथा स्वप्ने राव रक्षाने मामहरह तथा निहदवान प्रातः प्रबुद्धो बुद्धकौशिकः आराम कल्पवृक्षानां विराम सकलापदाम् अधिरामस्त्र लोकानां राव श्रीमानसल प्रभु तरुणौ रूपसम्पन्नौ सुकुमारौ महावलौ पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मदां रक्षः कुलिनिहन्तारौत्रा येदान्नौ रुघोत्तमौ आत्तसज्जधनुषा विशुस्पृशावक्षया शुगुनिसङ्गसंज्ञिनो रक्षणाय मम रामलक्ष्मणा वग्रतः पथितैव गच्छतां सन्नद्धः कवचे खड्गे चापवानुधरो युवा गच्छन्मनोऽर्थोऽस्माकं रामः पातु लक्ष्मणः रामो दाशरथिशूरो लक्ष्मणानि च बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रोगोत्तमः वेदांतवेद्यो वेद्यो सः पुराण बुर्जोत्तवा जालकीवलभ श्रीमान प्रमेय पराक्रमहा इत्येदानि ज्वलन्नित्यम अदभग्दश्रद्धयानविदा अश्वमेधाधिकं पन्युं संप्राप्नो चिन्तसमुशया रामं दौरवादरश्यमं बद्धम् क्रमपीतवा सम स्वंदिनाम भिरज्ज्बेर्न्ते संसारिनो रामल्लक्ष्मणपूर्वजं रघुवरं सीतापदिं सुन्दरं काकुस्थं करुणालमङ्गलनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसन्धन् दशरथतनयं श्यामलो शान्तमूर्तिं वन्दे लोकाविरामं रघुकुलदिलकं राघवौ रावणारिं रामाय रामभद्राय रामचन्द्राय वेदसी रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दनराम राम राम श्रीराम राम भरदाग्रज राम राम श्रीराम राम रामरणकलकश राम राम श्रीराम राम शरणं भव राम राम, राम। श्रीरामचन्द्रजरणो श्री मनसा स्मरामि श्रीरामचन्द्रजरणो वचसा गृणामि श्रीरामचन्द्रजरणो शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता मत रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयां जानेनैव जानेन जाने, जाने, जाने। दक्षिणे लक्ष्मणा यस्य वामे तु जुनकात्मजा पुरतो मार्जनयस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरम् राजीवनेत्रं रभवंशनाथं कारुण्यरूपं गुरुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुलवेगन् जितेन्द्रिगं बुद्धिमतां वरिष्ठं वातात्मजं वा नरोतमुख्यं श्रीरामदूतं शरणं प्रपद्ये पूजन्तं राम रामेति मधुरं मधुराक्षरम् आर्यः कविताशाखां वन्दे कोकिलम् आपदामपहरतारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भरजनं भवभेदानां अर्जनं सुखसम्पदां तर्जनीयमोदोतानां राम रामेति गरजनं रामो राजमनिःसदा विजीयते रामं रमेशं भजे रामेणाभिहदा निशाचरजमो रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामसदासोऽस्म्यहं रामेति तलयसरा भवतु मे भो राम मामुद्धरम् राम रामेति रामेति रमे रामे, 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 रामे मनोरमे सहस्रनामतत्तुल्यौ रामनामवरानिने श्रीबुधकौशिकुमनिवृजनौ श्रीरामरक्षास्तोत्रं श्रीसीतारामचन्द्रार्पणमस्तु ॐ भीमरूपे महारुद्रा वज्रहनुमानमारुती वनारे अञ्जनीसूता रामदूता प्रभञ्जना महावळे प्राणदाता सकला उठवे बले सौख्यकारे दुःखहरे धृतवैष्णवकायिका हरे रूपा सुन्दरा जगदन्धरा पातालदेवताहन्ता भव्यसिन्दोरलेपना लोकनाथा जगन्नाथ